नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। प्रधानमन्त्रिणा उत्कलदिवसस्य अभिनन्दनं कृतं। प्रधानमन्त्री नरेन्द्रमोदी समवासरे उत्कलदिवसस्य शुभकामनां दत्तवान्। प्रधानमन्त्रिणा सामाजिकगणमाध्यमेन एक्स् माध्यमेन अभिनन्दनं कृतं। सः ओडिसानगरस्य जनानां सफलतां समृद्धिं च कामनाम् अकरोत्। अस्मिन् दिने ओडिसानगरस्य समृद्धिः, संस्कृतिः, कार्यनीतिः समृद्धं जनसमुदायं स्मारयति। मुख्यमंत्री अरविंद केजरीवालः कारागारं गतं। दिल्लीनगरे मद्यदुर्नीतिसम्बन्धे धनशोधनप्रकरणे अद्य प्रवर्तननिदेशालयेन मुख्यमंत्री अरविंद केजरीवालं न्यायालये प्रस्तुतम्। सः अधुना न्यायिकनिग्रहे प्रेषितः अस्ति। राउस एवेन्यू न्यायालयेन केजरीवालः 15 एप्रिल्पर्यन्तं तिहार कारागारे प्रेषितः। ओडिशा आदर्शविद्यालयेषु नियुक्त्यर्थम् आवेदनपत्राणि आरभ्यन्ते। विद्यालय गणशिक्षा विभागस्य अन्तर्गतम् ओडिशा आदर्शविद्यालयः तथा ओडिशा माइनिंग आदर्शविद्यालयः इत्यत्र शिक्षकाणां प्राचार्याणां च 86,1300 पदं पूरणाय आवेदनप्रक्रिया सोमवासरात् आरब्धा अस्ति। आकाङ्क्षिणः एप्रिल् मासस्य 30 दिनाङ्कपर्यन्तं सायं 5:00 आवेदनं कर्तुं शक्नुवन्ति। मे 2 दिनाङ्कपर्यन्तम् आवेदनशुल्कं दातुं शक्यते। व्यापारस्य दृष्ट्या पारादीपः देशे प्रथमस्थानं प्राप्तवान्। पारादीपबन्दरः इत्यनेन व्यापारस्य अभिलेखः निर्मितः अस्ति। अस्मिन् वर्षे पारादीपबन्दरतः वस्तूनां निर्यातं कृत्वा देशे प्रथमं स्थानम् अभवत्। अस्मिन् वर्षे 45,100 मिलियन् मेट्रिक् टोन् व्यापारः अभवत्। गुजरातदेशस्य दीनदयालबन्दरः पंक्तिबद्धरूपेण प्रथमः आसीत्। चलितवर्षस्य समाप्तेः बहुपूर्वं 10 कोटि टन् शीर्षस्थाने आसीत्। सोमवासरतः केन्द्रीयविद्यालये नामाङ्कनं पञ्जीकरणम्। आगामि शैक्षणिकवर्षे केन्द्रीयविद्यालयेषु नामाङ्कनप्रक्रिया सोमवासरतः प्रचलति। बालकबालिकानां प्रथमतः दशमपर्यन्तं कक्षासु नामाङ्कनार्थं 15 एप्रिल्पर्यन्तं पञ्जीकरणं कर्तुं शक्नोति। तत्र प्रथमतः द्वितीयः तृतीयः च सन्ति। बालवाटिकायां नामाङ्कनार्थं रविवासरपर्यन्तं छात्राणाम् आयुः 3 6 वर्षाणां मध्ये भवितुम् अर्हति। पश्चिमबङ्गराज्ये भयङ्करः चक्रवातः, 5 मृताः, बहवः घातिताः। पश्चिमबङ्गराज्ये प्रचण्डचक्रवातस्य कारणेन 5 जनाः मृताः, 300 जनाः गम्भीररूपेण घातिताः च अभवन्। जलपायिगुडीमण्डले एषा घटना अभवत्। चक्रवातः प्रचण्डः आसीत् यत् कतिपयेषु निमेषेषु सर्वं नष्टम् अभवत्। समीपस्थस्य गृहस्य द्वारं भग्नं, वाहनानि, वृक्षाः च नष्टाः अभवन्। पलाण्डु ट्रक यानम् अग्निना प्रज्वलितं। मयूरभंज जिल्लायाः वाङ्गिरिपसे घाटीमार्गे दुर्घटना अभवत्। जातीय राजपथमार्गे एकं पलाण्डुपूरितं ट्रक यानं दग्धम् आसीत्। दग्धस्य कारणम् अज्ञातम् अस्ति। अग्निशामकाः अग्निशामनाय प्रयत्नाः निरन्तरं कुर्वन्ति। ट्रक चालकः नैव दृश्यते। चालकः ट्रक यानस्य अन्तः स्थास्यति इति मन्यते। अद्यतः तीव्रः ग्रीष्मः भविष्यति, अनन्तरं वर्षा भविष्यति। छत्तीसगढस्य उपरि चक्रवातस्य प्रभावात् विगत 24 घण्टासु ओडिसानगरस्य केषुचित् भागेषु वर्षा अभवत्। एतेन सह विगत 24 घण्टासु राज्यस्य केषुचित् मण्डलेषु बौद्ध तितिलागढ नगरयोः तापमानं 40 डिग्री उपरि आसीत्। माल्कानगिरी नगरे तु 41 डिग्री पर्यन्तं तापमानं ज्ञातं, परन्तु निम्नदाबस्य वायुगतेः च प्रभावेण केषुचित् तटीयजिल्लासु केषुचित् स्थानेषु लघुतः अधिकवृष्टिः भविष्यति। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।